भारतम् अत्र उपस्थिताः अस्माकं संस्कृतविभागस्य मुख्याः अध्यापकाः शिक्षकमहोदयाः अध्यापिका शिक्षिका महोदया प्रथमतः सर्वे नमस्करोमि तथा अत्र उपस्थिताः मम भ्रातरः भगिन्यः एवं सहपाठिनश्च। अद्य अहं शिक्षकदिवसस्य शुभावसरे इत्यस्मिन् विषये किञ्चित् वक्तुम् इच्छामि। अद्य वयं सर्वे जानीमः अद्य सेप्टेम्बर् मासस्य 5 दिनाङ्के शिक्षकदिवसः परिपाल्यते। अस्मिन् दिवसे डॉक्टर सर्वपल्ली राधाकृष्ण महोदयस्य जन्मतिथिः अस्ति। अतः अयं दिवसं वयं सर्वे शिक्षकदिवसरूपेण पाल्यते। डॉक्टर सर्वपल्ली राधाकृष्ण महोदयः महान् दूरदृष्टा आसीत्। महोदयस्य जन्म न केवल 5 दिनाङ्के गुरुदिवसः वर्षस्य सर्व एव दिनाः गुरुदिवसः सेप्टेम्बर् मासस्य 5 दिनाङ्के अभवत्। अस्य महोदयस्य पितुः नाम सर्वपल्ली वीरस्वामी महोदयः तथा मातुः नाम सीतम्मा आसीत्। सः उत्तमदार्शनिकः आदर्शवादी आचार्यः प्रसिद्धः लेखकः आसीत्। शिक्षकः अस्माकं जीवने अतीव महत्त्वपूर्णः अस्ति। शिक्षकः केवलम् अस्माकं अध्यापकः नास्ति, यः अस्माकं मार्गदर्शनं करोति सः अस्माकं कस्यापि कार्यस्य शुभारम्भे गुरोः आशीर्वादः आवश्यकः। परन्तु केवलम् अस्माकम् अध्यापकः नास्ति, सः अस्माकं मार्गदर्शकः मित्रदेवो च सन्ति। अस्माकं